दिवे दिवे देवानां भद्रा सुमतिर्जूयतां देवानागुरातिरविनो निवर्ततां देवानागुसख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रितम् अर्जमणं वरुणगुं सोममस्मिन् सरस्वती नः शुभगामयस्कमयारेरिकसायुगन्तो अदितिर्दौरदितिरन्तरिक्षमदितिर्माता सविता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेवि यतो यतः समीरसे ततो नो अवयं गुरुः सन्नः गुरुप्रजाभ्यो वयन्नः पशुभ्यः गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपति शुभदिकाङ्कां वीरवासिनीं ॐ श्रीमन्महागणाधिपतये नमः ॐ लक्ष्मीनारायणाय नमः ओम एतत् करो प्रधान देवता नमः निर्विघ्नमस्तु समुखस्य कन्दस्य लंबोदरस्य विघ्नाशनायक धूम्रकेतु सुपरिशो बालचन्द्रोपचारण द्वादशेनानि अवधि सूर्यादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संघर्षेव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीष्टसिद्ध्यर्थं पूजितो